ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अतः पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाकम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तवेद स वेदवित्। आदस्य चोर्ध्वं प्रसृता तस्य शाखा गुणप्रवृद्धा विषयप्रवाला। आदस्य मूलं यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके। न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यै। यस्मिन् गता न निवर्तन्ति भूयः त्वामेव चाद्यं पुरुषं प्रपद्ये। यतः प्रवृत्तिः पुरुषात् पुराणी। निर्मानमोहाजितसङ्गदोष आध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वैर्विमुक्तः सुखदुःखसंज्ञै गच्छन्त्यमूढः पदमव्ययं तत्। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। मामैवांशो जीवलोके जीवभूतः सनातनः। मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। स्तोत्रचक्षुस्पर्शनं च रसनं घ्राणमेव च आदिष्टाय मनश्चैव विषयानुपसेवते। उत्क्रामन्तस्थितं वापि भुञ्जनं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्त्यज्ञानचक्षुषा। यतान्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं। यतान्तोऽप्याकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चान्द्रामसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। गामविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वः सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। सर्वस्वचाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो
वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भाजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तमं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।